हमारे मध्य आचार्य दिलीप जी उपस्थित हैं। आप वैदिक परंपरा के माध्यम से पठन पाठन कराते हैं। आपने मुनि सत्यजीत जी से अनेक शास्त्रों का अध्ययन किया है। हमें ऐसे विद्वान से आज शुभ वचन सुनने को मिलेंगे। मैं आचार्य जी से निवेदन करता हूं कि आप हमें अपने शुभ वचनों से लाभान्वित करें। आचार्य दिलीप जी। ॐ तद्विष्णो परमं पदं सदा पश्यन्ति सूरयः दिवि वचक्षुरा ततम्। अद्य संस्कृतभाषायामेव वदामि। अद्य अस्यां यज्ञसभायां प्रातःकालव्यापिन्याम् उपस्थिताः अस्य गुरुकुलस्य अस्य आश्रमस्य सर्वेपि आचार्यगणाः, वानप्रस्थाः, अतिथयः, अथ च विद्याध्ययननिरताः, तत्तत् विद्यायां क्रियमाणश्रमाः सर्वेपि विद्यार्थिनः। अहं विद्यार्थिनः उद्दिश्य एव किञ्चित् शब्दादिविषये वक्तुमिच्छामि। अस्माकं सर्वोऽपि व्यवहारः शब्दमूलः वर्तते। कर्तव्याकर्तव्यस्य ज्ञानं, कः धर्मः कः अधर्मः, किं कर्तव्यं किम् अकर्तव्यम् इत्यादि सर्वमपि अन्ततः प्रामाणिकतया अस्माभिः शब्दशास्त्रादेव अवगन्तुं शक्यते। प्रत्यक्षप्रमाणेन अनुमानादिप्रमाणेन तत्र शब्दप्रमाणगम्यः यः अर्थः वर्तते स एव अर्थः अन्यैः प्रमाणैः पुष्टीक्रियते। अतः वास्तविकः यः धर्मः वर्तते, वास्तविकं यद् आचरणं वर्तते, तत्तु वेदादि ये आगमाः वर्तन्ते, शब्दप्रमाणानि वर्तन्ते, तद्वारा एव अस्माभिः वस्तुतः कर्तव्यार्थस्य बोधः, अकर्तव्यस्य अर्थस्य च बोधः प्राप्तुं शक्यते इति। तस्मात् कारणात् शब्दसम्बन्धी यद् ज्ञानं वर्तते तत्तु अत्यन्तम् अपेक्षितं वर्तते। शब्दज्ञानं, पदज्ञानं, वाक्यज्ञानं, यदि अथ च एतेषां परस्परं सम्बन्धः इति सर्वमपि यदि अवबुध्यते तदा एव सम्यग्रीत्या वाक्यार्थज्ञानं भवितुं शक्नोति। अथ च वाक्यार्थज्ञानद्वारा एव अस्माभिः तत्तत् आचरणं कर्तुं शक्यते तद्रीत्या। यदि वाक्यार्थः सम्यक् गृहीतः न भवति चेत् तत्र सिद्धान्तभेदः जायते। भेदे च सिद्धान्ते विचारभेदः, मतभेदः, मतवैभिन्यम् इति सर्वमपि शब्दादेव उत्पद्यते। गुजरातदेशे एव एकः सम्प्रदायः वर्तते, स्वामिनारायणसम्प्रदायः। तत्रैव अहम् इदानीं तत्र पाठयन् अस्मि। तर्हि स्वामिनारायणसम्प्रदाये मुख्यतया इदानीं भेदद्वयमस्ति। एके BAPS इति एके वर्तन्ते, अपरे च तत्र राजकोटसंस्थानमिति द्वितीयं वर्तते। इदानीं द्वयोर्मध्ये अपि सम्प्रदायभेदः उत्पन्नः। कथम् उत्पन्नः इति चेत् एकस्य शब्दस्य एके भिन्नमर्थं कुर्वन्ति, अपरे च भिन्नमर्थं कुर्वन्ति। तथा सति सर्वथापि आचरणभेदः, पूजापद्धतिभेदः इत्यादि सर्वोऽपि भेदः उत्पन्नः। यथा स्वामिनारायण इति शब्दः वर्तते, तर्हि ते वदन्ति यत् एके वदन्ति स्वामी च नारायणश्च इति स्वामिनारायणः। कः समासः जातः? द्वन्द्वसमासः। स्वामी च नारायणश्च इति स्वामिनारायणः, समाहारद्वन्द्वः। अथ च पुल्लिङ्गः, यथा ऊकालो ह्रस्वदीर्घप्लुतः, ह्रस्वश्च दीर्घश्च प्लुतश्च इति ह्रस्वदीर्घप्लुतः भवति। अपरे च किं वदन्ति?
स्वामी चासौ नारायणश्च स एव स्वामी वर्तते स एव च नारायणः वर्तते। इदानीं कः समासः जातः? कर्मधारयसमासः जातः। तर्हि इदानीं नारायणः स्वामी अभिन्नः, स्वामी भिन्नः नास्ति नारायणः, नारायणः अथ च स्वामी इति एक एव अर्थः। तथा सति ये एतन्मतानुयायिनः वर्तन्ते ते केवलम् एकस्य एव पूजनं कुर्वन्ति। तेषां मन्दिरेषु एका एव मूर्तिः भवति। किमर्थं? यतोहि स्वामी अपि स एव वर्तते, नारायणोऽपि स एव वर्तते। तर्हि एक एव नारायणः, स एव स्वामी विशेषणविशिष्टः वर्तते इति कृत्वा तेषां मन्दिरेषु एका मूर्तिः भवति। तथैव पूजनपद्धतिः वर्तते। द्वितीयं च अस्ति स्वामी च नारायणश्च इति ये वादिनः वर्तन्ते तेषां मते किं भवति? यत् स्वामी, यतोहि द्वन्द्वसमासे किं भवति? उभयपदार्थप्रधानो द्वन्द्वः, उभयोरपि पदयोः अर्थस्य तत्र प्राधान्यं भवति। यथा रामकृष्णौ गच्छतः इति ब्रूमश्चेत् तत्र गच्छति क्रियायां रामस्यापि अन्वयः भवति, कृष्णस्यापि अन्वयः भवति। अर्थात् रामोऽपि गच्छति कृष्णोऽपि गच्छति इति उभयत्रापि उभयोरपि पदयोः तत्र क्रियायाम् अन्वयः भवति। तर्हि इदानीं तत्र स्वामी नारायण इति उक्ते इदानीम् एका मूर्तिः भवति स्वामिनः। तेषां सम्प्रदाये यः पूजाभेदः, मूर्तिभेदः, सम्प्रदायभेदः, परस्परं च द्वयोर्मध्ये विद्वेषः, एतत् सर्वमपि उत्पन्नम्। इमे एतान् वदन्ति यत् इमे न सम्यक्कारिणः, इमे च एतान् वदन्ति इमे न सम्यक्कारिणः। उभयो पार्श्वे अपि इदानीं वैयाकरणं समाधानं वर्तते। यत् व्याकरणे पाणिनिना साक्षात् उक्तं यत् ऊकालो ह्रस्वदीर्घप्लुतः, तर्हि तत्र समाहारद्वन्द्वे अपि पुल्लिङ्गः भवितुं शक्नोति, एकवचनं भवितुं शक्नोति, पुल्लिङ्गः भवति। तर्हि अत्रापि समाहारद्वन्द्वः वर्तते। अपरे च तत्र कर्मधारयसमासं मन्यन्ते। तर्हि एवं रीत्या एकस्यैव शब्दः एक एव वर्तते, परन्तु पश्यन्तु अस्य शब्दस्य केवलं समासार्थभेदेन एव सर्वथापि तत्र सम्प्रदायभेदः, परस्परं विद्वेषः इत्यादि सर्वमपि उत्पन्नम् इदानीं दृग्गोचरी भवति। अनेन किम् आयाति? शब्दज्ञानम्। एतत् मया केवलम् उदाहरणार्थम् अत्र प्रस्तुतं यत् शब्दज्ञानस्य सम्यग् रीत्या अवबोधः, शब्दसम्बन्धिज्ञानं कुतः आवश्यकम् इति एतदर्थं। तर्हि शब्दज्ञानं यदि सम्यक् भवति चेदेव अस्माभिः अर्थबोधः सम्यक् अवगन्तुं शक्यते। तर्हि शब्दविषये एव अद्य अहं छात्रान् उद्दिश्य तेषाम् उपकृतये किञ्चित् शब्दविषये एव वदामि। भवद्भिः सर्वेपि जानन्ति एव शब्दाः त्रिविधाः भवन्ति। कति विधाः भवन्ति? नाम भेदकधर्माः अनेके वर्तन्ते, परन्तु अभिधायकः शब्दः, लाक्षणिकः शब्दः, व्यञ्जकः शब्दः इति साहित्यदृष्ट्या अहं वदामि। साहित्यदृष्ट्या शब्दाः त्रिविधाः सन्ति। अभिधायकाः शब्दाः, वाचकाः शब्दाः। अभिधायकाः वाचकाः इति एक एव अर्थः। द्वितीयमस्ति लाक्षणिकाः शब्दाः। तृतीयाः वर्तन्ते व्यञ्जकाः शब्दाः। तथैव इदानीं शब्दाः त्रिविधाः वर्तन्ते, तर्हि तेषाम् अर्थोऽपि त्रिविधः भवति। एकः भवति वाच्यार्थः। शब्दस्य, वाचकशब्दस्य यः अर्थः भवति सः वाच्यार्थः इति उच्यते। तथैव लाक्षणिकः यः शब्दः भवति तस्य अर्थः उच्यते लक्ष्यार्थः। तथैव एकः व्यञ्जकः शब्दः भवति, तर्हि व्यञ्जकशब्दस्य अर्थः किं भवति? व्यङ्ग्यार्थः। व्यङ्ग्य इति भवद्भिः भाषायामपि श्रूयते, अयं व्यङ्ग्यं करोति, तर्हि व्यङ्ग्य तत्र व्यङ्ग्यार्थः शब्दस्य। तर्हि इदानीं क्रमेण एतेषां शब्दानां
तत्र कथं प्रयोगः भवति इति वयं जानीमहे। पूर्वं तत्र अस्ति वाचकः शब्दः। तर्हि कः शब्दः वाचकः इति उच्यते? तर्हि तत्र कथयन्ति साहित्यकारः मम्मटः काव्यप्रकाशनामके स्वकीये ग्रन्थे प्रतिपादयति यत् साक्षात् सङ्केतितं योऽर्थम् अभिधत्ते स वाचकः। यः शब्दः साक्षात् सङ्केतितम् अर्थं वदति सः शब्दः किमुच्यते? वाचकः शब्दः इति उच्यते। इदानीं सङ्केतः कः इति प्रश्नः भवति। पश्यन्तु, वयं कस्यचित् शब्दस्य अर्थं कथं जानीमहे? यतोहि वाक्यार्थज्ञानाय पूर्वं पदार्थज्ञानम् अपेक्षितं भवति। यदि कस्यचित् वाक्यस्य अर्थः यदि ज्ञातव्यः अस्ति तर्हि पूर्वं पदस्य अर्थः अवबोद्धव्यः भवति। पदार्थज्ञाने सति एव वाक्यार्थज्ञानम् उत्पद्यते। यदि कस्मिंश्चित् वाक्ये यदि अहमेकं वाक्यं वदामि, बिडौजाः वृत्रासुरेण सह युद्धम् अकरोत् इति एकं वाक्यमस्ति। अस्य वाक्यस्य सम्यग्रीत्या अर्थबोधः कदा भवितुं शक्नोति? यदि अत्र प्रयुज्यमानानि यानि पदानि सन्ति तानि पदानि सम्यग्रीत्या यदि अवबुद्धानि भवन्ति तदा एव अस्य वाक्यस्य अर्थः अवबुध्यते। इदानीं बिडौजा शब्दस्य कः अर्थः इति यदि न ज्ञायते तर्हि अस्माभिः अस्य वाक्यस्य कः अर्थः इति अवबोद्धुं न शक्यते। तेन किम् आयातं? यद् वाक्यार्थज्ञाने पदार्थज्ञानं कारणं, पदार्थज्ञानपूर्वकम् एव वाक्यार्थज्ञानम् उत्पद्यते। तर्हि पदार्थज्ञानाय इदानीम् अस्माभिः यतितव्यं। तर्हि कथम् अस्माभिः पदार्थः अवबोद्धव्यः, पदस्य अर्थः कथम् अस्माभिः ज्ञायते? तर्हि अस्य पदस्य अयम् अर्थः इति यः बोधः भवति सः एव शक्तिग्रहः इति उच्यते। कश्चन बालकः वर्तते, सः गोपदार्थं न जानाति, गोशब्दः वर्तते, तस्य कः अर्थः अस्ति इति न जानाति, तर्हि तस्मै तस्य पिता वदति यत् इयं गौः इति निर्दिशति। तर्हि इदानीं सः बालकः किं जानाति? यद् गो इति अयं यः शब्दः वर्तते तस्य अयं पुरोवर्ती यः चतुष्पात् प्राणिविशेषः वर्तते सः तस्य अर्थः अस्ति इति सः जानाति। तर्हि इदानीं तेन शक्तिग्रहः नाम गोशब्दस्य शक्तिः कुत्र अस्ति? पुरोवर्तिनि प्राणिनि। पुरोवर्ती यः प्राणी वर्तते तत्र गोशब्दस्य शक्तिः वर्तते। नाम गोशब्दे एका शक्तिः वर्तते। का च सा शक्तिः इत्युक्ते गो इति उच्चारिते सति इदानीं पुरोवर्ती यः प्राणिविशेषः वर्तते सः अर्थः अस्माभिः अवबुध्यते। तर्हि अर्थबोधकता तत्र शब्दे भवति, सा एव शब्दनिष्ठा शक्तिः इति उच्यते। तर्हि यः शब्दः यस्मिन् अर्थे सङ्केतितः वर्तते, यथा गोशब्दः गवि सङ्केतितः वर्तते, अर्थात् गोशब्दस्य अर्थः पुरोवर्ती चतुष्पात् शासनाल आङ्गुल ककुद खुर विषाणादि अर्थरूपः यः अर्थः पुरोवर्ती वर्तते सः गोशब्दस्य अर्थः इति उक्तं चेत् इदानीं सः साक्षात् सङ्केतितः अर्थः इति भवति। तर्हि यः शब्दः साक्षात् सङ्केतितम् अर्थम् अवबोधयति सः शब्दः किमुच्यते? वाचकः शब्दः इति उच्यते। इदानीं गौः दुग्धं ददाति इति एकं वाक्यमस्ति। तर्हि अत्र वाक्ये गौशब्दस्य चतुष्पात् प्राणिविशेषः कश्चन अर्थः, दुग्धशब्दस्य पयः इति अर्थः इति अत्र अभिधायकाः इमे शब्दाः, वाचकशब्दाः। गौशब्दः इदानीम् अत्र वाचकत्वेन अस्ति। तस्य यः अर्थः भवति सः वाच्यार्थः। चतुष्पात् प्राणी या दुग्धं ददाति सः तस्य वाच्यार्थः। परन्तु इदानीं स एव गौशब्दः कश्चन जडः मन्दः पुरुषः वर्तते, तर्हि तत्र मान्द्यत्वं जडत्वम् इत्यादि दृष्ट्वा कश्चन तं पुरुषं वदति अयं गौः वर्तते। यदि
यथा गौः शब्दस्य प्रायेण वयं हिन्द्यादिभाषासु प्रयोगं न कुर्मश्चेत् गर्दभः गधा इति शब्दस्य प्रयोगः क्रियते। अयं गर्दभः वर्तते। तर्हि इदानीं गर्दभः यः शब्दः वर्तते तस्य अभिधार्थः वाच्यार्थः कः वर्तते? खरः, यः भारं वहति सः गर्दभः, गर्दभशब्दस्य मुख्यः अर्थः। सः मुख्यः अर्थः एव वाच्यार्थः इति उच्यते। परन्तु इदानीं कश्चन केवलं भारवहनं करोति, बुद्धिमान्द्यं यस्य वर्तते, जडत्वादिकं वर्तते, तर्हि तत्र यदि गर्दभः इति शब्दस्य प्रयोगः क्रियते तर्हि इदानीं तत्र गर्दभशब्दस्य सः मुख्यः अर्थः अस्ति वा? नास्ति। अयं पुरुषः गर्दभः अस्ति। हिन्द्यादिभाषासु अन्यासु अपि भाषासु भवन्तः गालिदानम् इति श्रुतं? गाली इति उच्यते। सर्वमपि अधिकाधिकं यत् गालिदानं वर्तते तत्सर्वमपि अभिधायां न भवति कदापि। प्रायेण क्वचित् क्वचित् अभिधायामपि भवति, परन्तु आधिक्येन तत्र सर्वमपि लाक्षणिकः अर्थः भवति। तत्र लक्षणायामेव उच्यते। यदि गर्दभः इति अगर्धभम् अपि गर्दभं यदि ब्रूमश्चेत् तत्र गाली प्रतीयते, भो गाली अनेन दत्तं। यदि गर्दभः वर्तते तमेव यदि वयं गर्दभः इति ब्रूमश्चेत् तत्र गाली नास्ति। मनुष्यः वर्तते तमेव मनुष्यः इति ब्रूमश्चेत् गाली न वर्तते। परन्तु यदि तत्रैव मनुष्ये गर्दभशब्दस्य प्रयोगः क्रियते तर्हि त्वया अहं कुतः गर्दभः इति उक्तः इति तत्र आक्षेपः क्रियते। तर्हि गर्दभशब्दस्य यः कश्चन पुरुषे या प्रवृत्तिः वर्तते तत्र सः शब्दः लाक्षणिकः इति उच्यते। यतोहि सः साक्षात् सङ्केतितमर्थं न वदति, अपि तु गर्दभनिष्ठाः ये जडत्व मन्दत्वादयः ये गुणाः वर्तन्ते, गर्दभे विद्यमानाः गुणाः, तेषां गुणानां समानता कस्मिंश्चित् पुरुषे वर्तते। तर्हि गुणसाम्यात् तस्मिन् पुरुषे गर्दभशब्दस्य प्रयोगः कृतः। तर्हि एतादृशाः ये शब्दाः ये भवन्ति ते शब्दाः लाक्षणिकाः शब्दाः उच्यन्ते। त एव शब्दाः, गर्दभशब्दः खरे प्रयुक्तोऽपि गर्दभ इत्येव, लाक्षणिकः अपि स एव गर्दभः शब्दः, परन्तु तस्य अर्थः भिद्यते। तर्हि अर्थभेदात् तत्र शब्दोऽपि भिन्नः भवति। यः लक्ष्यार्थं वदति सः लाक्षणिकः, अभिधार्थं वदति सः अभिधायकः इति। एवं रीत्या तत्र भेदः भवति। तर्हि इदानीं पश्यन्तु, शब्दस्य उच्चारणे सति यः अर्थः झटिति प्रतीयते सः तस्य शब्दस्य मुख्यः अर्थः भवति, स एव अभिधार्थः इति उच्यते। यथा गर्दभः भारं वहति इति वयं ब्रूमः, तर्हि अत्र गर्दभशब्दस्य कः अर्थः प्रतीयते? यः खरः वर्तते स एव गर्दभपदस्य अर्थः। यतोहि भारवहनं तत्र सम्भवति इति कृत्वा गर्दभशब्दस्य तत्र खरः इति अर्थः। खरः इति गर्दभशब्दस्यैव पर्यायवाची वर्तते। परन्तु कञ्चन पुरुषमुद्दिश्य यदि एतदुच्यते खरः भारं वहति इति, अयं खरः आगच्छति अथवा गर्दभः आगच्छति इति उच्यते, तर्हि इदानीम् अत्र गर्दभशब्दस्य यः मुख्यः अर्थः सः सम्भवति वा? न सम्भवति। कुतः? यतोहि सः यः आगन्ता वर्तते स तु मनुष्यः वर्तते, परन्तु शब्दः प्रयुज्यते गर्दभः, तर्हि कथं तत्र सम्भवः तस्य अर्थस्य? तर्हि मुख्यार्थबाधः तत्र जायते। लक्षणा कदा भवति? यदा मुख्यार्थस्य बाधा भवति। मुख्यार्थबाधे एव एतत् मुख्यार्थबाध एव लक्षणायाः बीजमस्ति। लक्षणावृत्ति तदा एव भवति यदा मुख्यस्य अर्थस्य बाधा भवति। यदि क्वचित् मुख्यार्थः सम्भवति तदापि लक्षणा यदि क्रियते तदा सः दोषः, लक्षणादोषः इति तत्र उच्यते। यदि मुख्यार्थः कथञ्चिदपि न सम्भवति तदा एव लक्षणायाः उपासना क्रियते, लक्षणा समुपास्यते। मुख्यार्थबाधे एव लक्षणा उपास्यते इति अस्ति। मुख्यार्थबाधः जातः तत्र काव्यप्रकाशे एवम् उक्तं,
मुख्यार्थबाधे तद्योगे रूढितोऽथ प्रयोजनात् इति एकः तत्र लक्षणायाः लक्षणं वर्तते। मुख्यार्थबाधे सति तेन योगे सति लक्षणा भवति। तर्हि तत्र प्रसिद्धमेव उदाहरणं वर्तते गङ्गायां घोषः इति। तर्हि गङ्गायां घोषः इत्युक्ते आभीरपल्ली ये गोपालनादिकं कुर्वन्ति तेषां बस्ति इति हिन्दीभाषायाम् उच्यते, सा संस्कृतभाषायां घोषः इति पदेन उच्यते। तर्हि गङ्गापदस्य कः अर्थः? यः जलप्रवाहरूपः, जलस्य यः प्रवाहः वर्तते सा एव गङ्गा इति पदवाच्या वर्तते। अथ च गङ्गा अत्र घोषस्य अधिकरणमस्ति। गङ्गायाम् इति सप्तमी विभक्ति वर्तते चेत् सप्तम्याः कः अर्थः? अधिकरणं सप्तम्याः अर्थः। तर्हि गङ्गा तत्र अधिकरणं वर्तते, वस्ति घोषः इति आधेयः वर्तते। तर्हि जलप्रवाहस्य उपरि बस्ति भवितुं शक्नोति वा? न भवितुं शक्नोति। तर्हि इदानीं यदि अत्र गङ्गाशब्दस्य जलप्रवाह एव अर्थः स्वीक्रियते तर्हि अस्य वाक्यस्य अर्थबोधः सम्यक् न भवति। अर्थः बाधितः वर्तते, नाम मुख्यः यः अर्थः वर्तते सः बाधितः वर्तते, यतोहि तत्र घोषसत्तायाः योग्यता एव नास्ति इति कृत्वा अत्र इदानीं गङ्गाशब्दस्य कः अर्थः इति उक्ते सति इदानीं गङ्गासमीपवर्ती यः वर्तते गङ्गातटं स एव गङ्गाशब्दस्य अर्थः। परन्तु गङ्गाशब्दस्य तु जलप्रवाहः अर्थः भवति। गङ्गातटस्य कृते तु गङ्गातटम् इति वा प्रयोक्तुं शक्यते, अथवा तटं, तटी, तटः इत्यादि किमपि प्रयोक्तुं शक्यते। तर्हि गङ्गाशब्दः गङ्गातटे कथम् आगतम् इत्युक्ते तत्र लक्षणयावृत्त्या गङ्गाशब्दः गङ्गातटमपि वदति, यतोहि गङ्गासम्बद्धं वर्तते। तर्हि तद्योगे, तत्र लक्षणे तद्योगे इत्युक्ते तत्सम्बद्धे लक्षणा भवति। तर्हि इमे ये शब्दाः वर्तन्ते, एतादृशाः शब्दाः ते लाक्षणिकाः शब्दाः इति उच्यन्ते। इदानीं पश्यन्तु, गङ्गायां घोषः इत्यत्रैव अस्माभिः वस्तुतः वक्तव्यं किं वर्तते? गङ्गातटे घोषः इति अस्माकम् अभिप्रायः वर्तते। यदि केवलम् एतावान् अभिप्रायः स्यात् तदा तु किमर्थं गङ्गायां घोषः इति उच्यते? गङ्गातटे घोषः इति उच्यताम्, स एव अर्थावबोधः जायते। गङ्गायां घोषः इति उक्त्वा पुनः तत्र मुख्यार्थं बाधित्वा मुख्यार्थबाधः भवति, तदनन्तरं पुनः गङ्गातटरूपः अर्थः स्वीक्रियते। तर्हि किमर्थं तथा क्रियते इत्युक्ते तत्र प्रयोजनात्, लक्षणायां सदैव किञ्चित् प्रयोजनं भवति, किमपि प्रयोजनम् उद्दिश्य एव लक्षणा तत्र आश्रियते। तर्हि तत्र यत् प्रयोजनं वर्तते सः प्रयोजन एव तत्र व्यङ्ग्यार्थः इति उच्यते। इदानीं गङ्गाशब्द एव वाचकः अपि वर्तते। गङ्गाशब्द गङ्गायां घोष इत्यादिषु स एव लाक्षणिकः वर्तते। इदानीं गङ्गायां घोषः इति यदा उच्यते तर्हि गङ्गानिष्ठाः ये धर्माः वर्तन्ते, यथा शीतलता, गङ्गायां गङ्गासमीपवर्ती यः प्रदेशः भवति सः शीतलः प्रदेशः भवति। शीतलत्वं, पावनत्वम् इत्यादयः ये गङ्गायां धर्माः वर्तन्ते तेषां धर्माणामपि तत्र यः घोषः वर्तते, आभीरपल्ली बस्ति या वर्तते, तत्र सा बस्ति, तत्र बस्ति मध्ये शीतलता वर्तते, शैत्यं वर्तते, पवित्रता वर्तते इत्यादि धर्माः तत्र प्रतीयन्ते। तर्हि इदानीं व्यञ्जनायाः अपरमपि एकम् उदाहरणं दत्वा स्ववाचं विरमामि। यथा सर्वेपि छात्राः पठन्तः सन्ति, इदानीं तत्र आचार्येण उक्तं गगने मेघाः आगताः अथवा मेघाच्छन्नं गगनम् अस्ति इत्युक्ते येन छात्रेण तत्र छदिशि वस्त्राणि आततानि वर्तन्ते सः छात्रः झटिति धावित्वा गत्वा तत्र वस्त्राणि आनयति। इदानीं तत्र आचार्येण तु वस्त्राणि आनय इति नोपदिष्टं,
तेन केवलम् एतावदुक्तं यत् मेघाच्छन्नं गगनम् इति। तर्हि तेन छात्रेण कथम् एतदवबुद्धं यत् वस्त्राणि आनेतव्यानि इति, अथवा यदपि धान्यादिकं बहिः शोषणाय स्थापितं वर्तते तद् अन्तरानेतव्यमिति कथं तेन अवबुद्धं? तर्हि तत्र उच्यते सा एव शब्दनिष्ठा व्यञ्जनाशक्तिः वर्तते, व्यञ्जनाव्यापारः वर्तते। नाम शब्दः वर्तते मेघाच्छन्नं गगनं, वस्तुतः तत्र मुख्यार्थबाधा अपि नास्ति, परन्तु अनेन वाक्येन अन्य एव यः अर्थः ज्ञातः सः कथं ज्ञातः इत्युक्ते अस्मिन् वाक्ये एका शक्तिः वर्तते व्यञ्जनाशक्तिः, तया शक्त्या सः व्यङ्ग्यार्थः, वस्त्राणि आनेतव्यानि इति यः अर्थः उत्पन्नः सः व्यङ्ग्यार्थः इति तत्र उच्यते। तर्हि एवं रीत्या शब्दनिष्ठा शब्दस्य त्रैविध्यम् अत्र प्रतिपादितं यत् वाचकः, लाक्षणिकः, व्यञ्जकः। तर्हि एवं रीत्या शब्दज्ञानं यदि वयं कुर्मश्चेत् बहुत्र अर्थावबोधे सारल्यम् उत्पद्यते। तर्हि एतावदेव प्रतिपाद्य सर्वान् अभिनन्द्य स्ववाचं विरमामि। ओम शम्। मैं आचार्य दिलीप जी का बहुत बहुत धन्यवाद करता हूँ। आपने अपने संस्कृत भाषा में वाणी के माध्यम से शब्दों के महत्व को, शब्दों की त्रिविध प्रकार को हमारे सामने प्रस्तुत किया, और शब्दों के सही ज्ञान से हम वाक्यार्थ को भी वाक्य के सही अर्थ को पकड़ सकते हैं, इसको बताया। इसलिए आचार्य दिलीप जी का मैं पुनः भूरिशः धन्यवाद करता हूँ। अथ शांति पाठः। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः, पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः, वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः, सर्वं शान्तिः, शान्तिरेव शान्तिः, सामा शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते जी।